गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरीप्रदानवनिता जनमात्रभाजी सर्वेण मन्द्रनुतिभिः समुपास्यमानं सङ्घर्षणात्मकमदीश्वर संश्रये त्वाम्। भद्रास्वनामक इलावृतपूर्ववर्षे भद्रस्रवोभिः ऋषिभिः परिणूयमाणं कल्पान्धकूटनिगमोद्धरणप्रवीणं ध्यायामि देवहयसीशतनुं भवन्तम्। ध्यायामि दक्षिणकदे हरिवर्षवर्षे प्रह्लाद्यमुखपुरुषैः परिवेश्यमानम् उत्तुङ्गसाङ्गतवलाकृतिमेघसूत ज्ञानप्रदं नरहरिं भगवन् भवन्तम्। वर्षे प्रदीचि ललितात्मनिकेतुमाले लीलाविशेषललितस्मितसोपदानाङ्कं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः प्रियाय धृतकामधनुं भजे त्वाम्। रम्ये पुदीशि खलु रम्यकनाम्नि वर्षे तत्वर्षनादमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरकृत्सूपान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मयसमाक्मयमौत्तराहम् आसीनमत्रिधृतिकर्मडकामडाङ्कम् संसेवते पितृकणप्रवरोर्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मन्। किं चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्द्रनुदिप्रभेदैः तं शाक्रकृष्टकणपृष्ठकरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते। यां यां दिशं भजति किं पुरुषाज्ञवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन्। प्लाक्षेर्करूपमयि साल्मलयिन्दुरूपं द्वीपे भजन्ति कुसनामणिवक्निरूपं क्लौञ्चेम्बुरूपमदवायुममं च साके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः। सर्वैर्त्रिवादिभिरुडु प्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वपि कल्प्यमानैः तं सिंशुमारवपुषा महतामुपास्यः सन्त्यासुरुन्दिनरकं मम सिन्धुषायिन्। पातालमूलभुविशेषधनुं भवन्तं लोलैककुण्टलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरकदान् गुरुकेहनाथ। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।